ओम श्री गणेशाय नमः। अथ श्री नवग्रह कवचम। ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालं रोहिणीपतिः मुखमंगारकः पातु कंठस्य सतिनंदनः बुद्धिजीवः सदा पातु हृदयं भृगुनंदनः जठरस्य शनि पातु जिह्वां मे दितिनंदनः पादौ केतु सदा पातु वाराः सर्वांगमेव च तिथयोष्टो दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशि सदा पातु योगास्य स्थैर्यमेव च गुह्यां लिंगं सदा पान्तु सर्वे ग्रहां सुप्रदा अणिमादीन सर्वाणि लभते यः पठे ध्रुवम् एतां रच्चां पठेद्यस्तु भक्त्या सा प्रयता सुधी सा चिरायु सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्या सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत बद्धो मोच्येत बंधनात् जले स्थले चान्तरिक्षे कारगारे विशेषता या करे धार्ये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमंगारकः पातु कंठस्य सतिनंदनः बुद्धिजीवः सदा पातु हृदयं भृगुनंदनः जठरस्य शनि पातु जिह्वां मे दितिनंदनः पादौ केतु सदा पातु वाराः सर्वांगमेव च तिथयोष्टो दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशि सदा पातु योगास्य स्थैर्यमेव च गुह्यां लिंगं सदा पान्तु सर्वे ग्रहां सुप्रदा अणिमादीन सर्वाणि लभते यः पठे ध्रुवम् एतां रच्चां पठेद्यस्तु भक्त्या सा प्रयता सुधी सा चिरायु सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्या सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत बद्धो मोच्येत बंधनात् जले स्थले चान्तरिक्षे कारगारे विशेषता या करे धार्ये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमंगारकः पातु कंठस्य सतिनंदनः बुद्धिजीवः सदा पातु हृदयं भृगुनंदनः जठरस्य शनि पातु जिह्वां मे दितिनंदनः पादौ केतु सदा पातु वाराः सर्वांगमेव च तिथयोष्टो दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशि सदा पातु योगास्य स्थैर्यमेव च गुह्यां लिंगं सदा पान्तु सर्वे ग्रहां सुप्रदा अणिमादीन सर्वाणि लभते यः पठे ध्रुवम् एतां रच्चां पठेद्यस्तु भक्त्या सा प्रयता सुधी सा चिरायु सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्या सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत
बद्धो मोचेत बंधनात्। जले स्थले चांतरिक्षे कारगारे विशेषता। या करे धार्ये नित्यं भयं तस्य न विद्यते। ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य चाधारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता। काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत्। बहुपत्या जीववत्सा कवचस्य प्रसादतः। शिरो में पातु मार्तंडो कपालं रोहिणीपतिः। मुखमंगारकः पातु कंठस्य सतिनंदनः। बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः। जठरस्य शनि पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशो राशि सदा पातु योगाश्च स्थैर्यमेव च। गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहां सुप्रदा। अणिमादीन सर्वाणि लभते यः पठेत् ध्रुवम्। एतां रच्चां पठेद् यस्तु भक्त्या सा प्रयता सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्या सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मोचेत बंधनात्। जले स्थले चांतरिक्षे कारगारे विशेषता। या करे धार्ये नित्यं भयं तस्य न विद्यते। ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य चाधारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता। काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत्। बहुपत्या जीववत्सा कवचस्य प्रसादतः। शिरो में पातु मार्तंडो कपालं रोहिणीपतिः। मुखमंगारकः पातु कंठस्य सतिनंदनः। बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः। जठरस्य शनि पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशो राशि सदा पातु योगाश्च स्थैर्यमेव च। गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहां सुप्रदा। अणिमादीन सर्वाणि लभते यः पठेत् ध्रुवम्। एतां रच्चां पठेद् यस्तु भक्त्या सा प्रयता सुधी। सा चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्या सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मोचेत बंधनात्। जले स्थले चांतरिक्षे कारगारे विशेषता। या करे धार्ये नित्यं भयं तस्य न विद्यते। ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य चाधारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता। काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत्। बहुपत्या जीववत्सा कवचस्य प्रसादतः। शिरो में पातु मार्तंडो कपालं रोहिणीपतिः। मुखमंगारकः पातु कंठस्य सतिनंदनः। बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः। जठरस्य शनि पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशो राशि सदा पातु योगाश्च स्थैर्यमेव च। गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहां सुप्रदा।
अणिमादीन शर्वाणि लभते यः पठे ध्रुवम् एतां रच्चां पठेद् यस्तु भक्त्या सा प्रयता सुधी सा चिरायु सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्या सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत बद्धो मोच्येत बंधनात् जले स्थले चान्तरिक्षे कारगारे विशेषता या करे धार्ये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य सतिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरस्य शनि पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहां सुप्रदा अणिमादीन सर्वाणि लभते यः पठे ध्रुवम् एतां रच्चां पठेद् यस्तु भक्त्या सा प्रयता सुधी सा चिरायु सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्या सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत बद्धो मोच्येत बंधनात् जले स्थले चान्तरिक्षे कारगारे विशेषता या करे धार्ये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य सतिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरस्य शनि पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहां सुप्रदा अणिमादीन सर्वाणि लभते यः पठे ध्रुवम् एतां रच्चां पठेद् यस्तु भक्त्या सा प्रयता सुधी सा चिरायु सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्या सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत बद्धो मोच्येत बंधनात् जले स्थले चान्तरिक्षे कारगारे विशेषता या करे धार्ये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य सतिनन्दनः
बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरस्य शनि पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहां सुप्रदा अणिमादीन सर्वाणि लभते यः पठेत् ध्रुवम् एतां रच्चां पठेद्यस्तु भक्त्या सा प्रयता सुधी सा चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्या सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत बद्धो मोच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः या करे धार्ये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य चाधारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य सतिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरस्य शनि पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहां सुप्रदा अणिमादीन सर्वाणि लभते यः पठेत् ध्रुवम् एतां रच्चां पठेद्यस्तु भक्त्या सा प्रयता सुधी सा चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्या सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत बद्धो मोच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः या करे धार्ये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य चाधारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य सतिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरस्य शनि पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहां सुप्रदा अणिमादीन सर्वाणि लभते यः पठेत् ध्रुवम् एतां रच्चां पठेद्यस्तु भक्त्या सा प्रयता सुधी सा चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्या सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत बद्धो मोच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः या करे धार्ये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुरुवङ्गनागमः
सर्वपापैः प्रमुच्येत कवचस्य चाधारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः।